नमश्चंडिकायै। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। ओम श्री दुर्गाये नमः। अथ श्री दुर्गा सप्तशती प्रथमो अध्यायः। प्रथम अध्याय में मेधा ऋषि का राजा सुरथ और समाधि को भगवती की महिमा बताते हुए मधुकैटभ वध का प्रसंग सुनाने की कथा है। विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छंदः नंदाशक्तिः रक्तदंतिका बीजम अग्निस्तत्वम् ऋग्वेदः स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। ओम खड्गं चक्र गदेषु चाप परिगान् शूलं भुसुण्डिं शिरः शंखं संदधतिं करे स्त्री नयनां सर्वांगभूषावृताम् नीलास्मद्युतिमास्य पाददशकां शेवे महाकालिकां यामस्तोत्स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चंडिकायै। ओम ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मनवन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषे अंतरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रा निवोरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवत् युद्धमति प्रबलदण्डिनः न्यूनैरपि सौतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो अभवत् आक्रान्तः सो महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापृतं तत्रापि स्वपुरे दतः ततो मृगयाव्याजेन हृतस्वाम्यः स्वभूपतिः एकाकी है मारुह्य जगाम गहनं वनं स तत्राश्रम मद्राक्षीत द्विजवर्यस्य मेधसः प्रशान्तस्वपदाकीर्णं मुनिशिष्योपशोभितं तस्थो कञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोऽचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैर्सद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स्वप्रधानो मे शूरहस्ति सदा मदः मम वैरी वसंयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधन भोजनेः अनुवृत्तिं ध्रुवं ते अद्य कुर्वन्तन्यमहीभृताम् असम्यग्वैशीलैस्तेः कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः स्वपृष्ठस्तेन कस्त्वं भो हेतुश्चागमने यत्र कः स्वशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रश्रयावणतो नृपं वैश्युवाच समाधिर्नाम वैश्यो अहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारेः पुत्रैरादाय मे धनं वनं भ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच
गैर्निरस्तो भवाल्लुब्धे पुत्रदारादिभिर्धनेः तेषु किं भवतः स्नेहमनुबध्नाति मानसं। वैश्युवाच एवमेतद्यथा प्राह भवान् असमद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। येह संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरं। मार्कण्डेय उवाच ततस्तो सहितो विप्र तं मुनिं समुपस्थितो समाधिर्नाम वैश्यो वसो स च पार्थिवसत्तमः कृत्वा तूतो यथा न्यायं यथार्हं तेन संविदम्। उपविष्टो कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवो राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखायन्मे मनसः स्वचित्तायत्तां विना। मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तम। अयं च निकृतः पुत्रैर्नारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो। दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसो तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि। ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक्। तिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिन अस्तुल्यदृष्टयः। ज्ञानिनो मनुजाः सत्यं किं तु ते न हि केवलम्। यथो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां। मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः। ज्ञाने अपि सति पश्येतान् पतङ्गान् च वचञ्चुषु कन्मोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषाः सुतान् प्रति। लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः। महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः। महामाया हरश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदे तच्चराचरम्। सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मवेदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्ये कारणविकृते
आस्तीर्ये शेषं भजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतो स नाभिकमले विष्णोः अस्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभुः ब्रह्मवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका अस्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्य विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतो अस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं ह्रीस्त्वमेश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुसुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वती सुन्दरी परा परानां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं अस्तु यसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्ति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोऽतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावेह स्वैरुदारेर्देवी संस्तुता मोह्येतो दुराधरसावसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरो ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्राश्च नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थो ब्रह्मणो अव्यक्तजन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे अहिंसयनात्ततः स ददृशे च तो मधुकैटभो दुरात्मानावतिवीर्यपराक्रमो क्रोधरक्ते चनावत्तुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरो अस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिभृतं मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां कथितो भगवान् कमलेक्षणः आवाङ्जहीन यत्रोर्विसलिलेन परिप्लुता ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं
प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ऐं ॐ इति श्रीमार्कण्डेय पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। ॐ नमः चण्डिकायै।